अथ श्रीसुकृतम् ॐ हिरण्यवर्णामिति पञ्जरसरदस्य सोऽप्तस्य आनन्दकर्दमशुक्लिकेन्द्रासुता ऋषयः श्रीरग्निश्च देवता सूक्तेऽस्मिन्नभ्यास्तिस्रोऽनुष्टुभः कांशोऽस्मिति तदर्थे बृहते चन्द्राप्रभासाम् आदित्यवर्णे इति पञ्चमे षष्ठो दृष्टुव ततोऽष्टामनुष्टुभः ताम् आवह जातवेदप्रस्तारपङ्क्तिच्छन्दस्का यदि नानाछन्दांसे हिरण्यवर्णामिति वेदम कांशोऽस्मितामिति शक्तिः ताम् आवह जातवेद इति कीलकम्। श्रीमहालक्ष्मी प्रीत्यर्थे पाठे विनियोगः। ध्यानम्। ॐ अरुणकमलसस्था पत्रजापमुजवर्णा करकमलधृतिष्ठाभियोगमाम्बुजा च मणिमुकुटविचित्रालङ्कृता कल्पजालये सकलभुवनमाता सन्ततं श्रीश्रियै नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं पुरुषाणाम् अश्ववर्णां रथमध्यां हस्तिनादप्रमोदिने श्रियं देवीमुपह्वये सृजमा देवीमुदसता कां सुस्मितां हिरण्यप्राकारा मात्रं ज्वलन्ति मे तृप्तां तर्पयन्ति मे मदने स्थिता पद्मवर्णा तामिहोपभये श्रियम् चन्द्राप्रभासा यशसा ज्वलन्ति श्रियं लोके देवदुष्टामुदाना तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मेनस्य तां त्वां वृणे। आदित्यवर्णे तपसोऽधि जातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायश्च बाह्या अलक्ष्मीः उभये त्वामदेव सखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमूर्धिं ददातु मे। शक्तिपाशामलां ज्येष्ठां लक्ष्मीना सयाम्यहम् अभोदिमसमृद्धिं च सर्वान् गृहात् गन्धद्वारां मधुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरेण सर्वभूतानां तामिहोपभुजश्रियम् मनसत्ता ममाकोटिवातः सत्यमसीमहे पशूनां रूपमन्यस्य मयस्ते श्रयतां यशः कर्दमेन प्रजाहूता मयि सम्भव कर्दमा। श्रियं वासय मे कुले मातरं पद्ममालिनि मे आपस्सृजन्तु स्निग्धानि सिक्ते तव मे गृहे निजदेवि श्रियं वासय मे कुले अग्रा पुष्करिणी पुष्टिं पिङ्गला पद्ममालिनी इन्द्रां हिरण्मयी लक्ष्मी जातवेदो आवह अग्रां व्यक्करिणी सुवर्णा हेममालिनी सूर्यां हिरण्मयी लक्ष्मी जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं प्रभोतङ्गावो दास्यस्वाणविन्दयं यत्सुचे प्रयतो भूत्वा धिया आदाज्यमनवहम सुप्तं वन्दरसरतं च श्रीकामः सततं जपे पद्मानने पद्मवे पद्मपत्रे पद्मप्रिये पद्मदलायताक्षे विश्वप्रिये विष्णुमनानुकूले तत्पादपद्मं मयि सन्निधत्स्व। पद्मानने पद्मोरो पद्माक्षि पद्मसंहरे तन्मे भजसि पद्माक्षियेन सोऽक्षमलभाम्यहम्। अश्वदायी गोदायी धनदायी महाधने धनं मे सतं देवी सर्वकामां सदेहि मे। पुत्रपौत्रधनधान्यमहस्तस्वास्वतवीरथम प्रजानां भवसि माता आयुष्मन्तं करोतु मे। धनमग्निर्धनं वायोधनं सूर्योधनं वशोः धनमिन्द्रो बृहस्पतिर्वरुणो धनमस्मिना वैनते यशोमं विवसोमं विवत वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः। न क्रोधो न तमात्सर्या न लोभो न शुभं मतिः भवन्ति कृतपुण्यानां भक्त्या श्रेषो तदापि न। सरसिगन्धय सराजहस्ते भवलतरां सुखगन्धमाल्लशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम्। विष्णुपत्नीं क्षमां देवीं माधवे माधवप्रिया लक्ष्मीं प्रियसखीं भूमे नमाम्यच्युतवल्लभा। महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। आनन्दकर्दमश्रीरश्चिक्लेदयिति विस्मृताः ऋषयश्रियपुत्राः श्रीर्देवतामताः ऋणरोगादिदारिद्र्या पापक्षुरप्रमुच्यमः भयशोकमनस्तापानः सन्तु मम सर्वदा। या सा पद्मासनस्था विपुलकलितटे पद्मपत्रायताक्षी गम्भीरावर्तनाभिस्तनभरणमिता शुभ्रवस्त्रोत्तरीया लक्ष्मीदिव्यैकचन्द्रैर्मणिगणखचितैः स्नापिता हेमगम्भैः नित्यं सावदमहस्ता वसतु मम गृहे सर्वमाङ्गल्ययुगदाः। सिद्धलक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मी सा प्रसन्ना मम सर्वदा। बलाङ्कुशो वासो भीतिमुद्राङ्करैर्वहन्ति कमलासनस्था बालार्ककोटिप्रतिभाम त्रिनेत्रा भजेऽहमाद्यमजगदीश्वरिमिता श्रीर्वर्चस्यमायुस्समारोग्यमाविदाक्षवाणं हीयते धनं धान्यं पशुं बहुपत्रराः सदसंवत्सरमदीर्घायः। ॐ सक्तुमिवतित ऊना पुरन्तो यत्र धीरा मनसा वाचमक्रत अत्रा सखाय सक्षायामते भद्रैषा लक्ष्मणिहिताभिवाचे। ॐ जातवेदसे सुनवाम सोममराते यतो निरः पिबेदाः सनः परसदति अर्घाणि विश्वा नावेव सिंहं दुरितात्यग्निः पावकानः सरस्वती राजभर्वाजिनीवते यज्ञं वश्वर्यावशः। हरिः ओम्।